सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ओम श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ 80तमोऽध्यायः। राजोवाच भगवन्यानि चान्यानि मुकुन्दस्य महात्मनः वीर्याण्यनन्तवीर्यस्य श्रोतुमिच्छामहे प्रभो। को नु श्रुत्वा सकृद्ब्रह्मन् उत्तमश्लोकसत्कथाः विरमेत विशेषज्ञो विषण्णः काममार्गणैः। सा वाग्यया तस्य गुणान् गृणीते करोच तत्कर्म करो मनश्च। स्मरेद्वसन्तं स्थिरजङ्गमेषु शृणोति तत्पुण्यकथा सकर्णः। शिरस्तु तस्योभयलिङ्गमानमेत् तदेव यत्पश्यति तद्धि चक्षुषः। अङ्गानि विष्णोरथ तज्जनानां पादोदकं यानि भजन्ति नित्यं। सूत उवाच विष्णुरातेन सम्पृष्टो भगवान् बादरायणिः वासुदेवी भगवती निमग्नहृदयो ब्रवीत्। श्रीशुक उवाच कृष्णस्यासीत् सखा कश्चिद् ब्राह्मणो ब्रह्मवित्तमः विरक्त इन्द्रियार्थेषु प्रशान्तात्मा जितेन्द्रियः। यदृच्छयोपपन्नेन वर्तमानो गृहाश्रमे तस्य भार्या कुचैलस्य क्षुक्षामा च तथाविधा। पतिव्रता पतिं प्राह म्लायता वदनेन सा दरिद्रासीदमाना सा वेपमानाभिगम्य च। ननु ब्रह्मन् भगवतः सखा साक्षात् श्रियः पतिः ब्रह्मण्यश्च शरण्यश्च भगवान् सात्वदर्शभः। तं उपैहि महाभाग साधूनां च परायणं दास्यति द्रविणं भूरि सीदते ते कुटुम्बिने। आस्तेऽधुना द्वारवत्यां भोजवृष्ण्यन्दकेश्वरः स्मरतः पादकमलम् आत्मानम् अपि यच्छति। किं वर्तकामान् भजतो नात्यभीष्टान् जगद्गुरुः। स एवं भार्यया विप्रो बहुशः प्रार्थितो मृदु। अयं हि परमो लाभ उत्तमश्लोकदर्शनम् इति सञ्चिन्त्य मनसा गमनाय मतिं दधे। अप्यस्त्युपायनं किञ्चिद् गृहे कल्याणि धीयताम्। याचित्वा चतुरो मुष्टीन् विप्रान् पृथुकतण्डुलान् चैलखण्डेन तान् बद्ध्वा भर्त्रे प्रादातुपायनं। सा तानाधाय विप्राग्र्यः प्रययौ द्वारकां किल। कृष्णसन्दर्शनं मह्यं कथं स्यादिति चिन्तयन् त्रीणि गुल्मान् यतीयाय तिस्रः कक्षाश्च सद्विजः। विप्रो गम्यान्धक वृष्णीनां गृहेष्वच्युतधर्मिणां गृहं द्वयष्टसहस्राणां महिषीणां हरेर्द्विजः। विवेशैकतमं श्रीमद् ब्रह्मानन्दं गतो यतां तं विलोक्याच्युतो दूरात् प्रिया पर्यङ्कमास्थितः। सहसोत्थाय चाभ्येत्य दोर्भ्यां पर्यग्रहीन्मुदा सख्योः प्रियस्य विप्रर्षेः अङ्गसङ्गातिनिर्वृतः। प्रीतो व्यमुञ्चदबिन्दून् नेत्राभ्यां पुष्करेक्षणः। अतोपवेश्य पर्यङ्के स्वयं सख्यो समर्हनम् उपहृत्यावनिध्यास्य पादौ पादावने जनीः। अग्रही चिरसा राजन् भगवान् लोकपावनः व्यलिम्पद् दिव्यगन्धेन चन्दाना गुरुकुङ्कुमैः। धूपैः सुरभिर्मित्रं प्रदीपावलिभिर्मुधा अर्चित्वा वेद्यताम्बूलं गां च स्वागतमब्रवीत्। कुचैलं मलिनं क्षामं
द्विजं धमनि सन्ततम् देवी पर्यचरत् साक्षात् चामरव्यजनेन वै अन्तःपुरजनो दृष्ट्वा कृष्णेनामलकीर्तिना विस्मितो भूदति प्रीत्या अवधूतं सभाजितं किमनेन कृतं पुण्यम् अवधूतेन भिक्षुना श्रियाहीनेन लोकेऽस्मिन् गर्हितेनादमेन च योऽसौ त्रिलोकगुरुना श्रीनिवासेन संवृतः पर्यङ्कस्तां श्रियं हित्वा परीष्वक्तोऽग्रजो यथा कथयाञ्चक्रदुर्गाताः पूर्वा गुरुकुले सतोः आत्मनो ललिता राजन् करो गृह्य परस्परं श्रीभगवानुवाच अपि ब्रह्मन् गुरुकुलाद् भवता लब्धदक्षिणात् समावृत्तेन धर्मज्ञ भार्योढासदृशीन वा प्रायो गृहेषु ते चित्तम् अकामविगतं तथा नैवाति प्रीयसे विद्वन् धनेषु विदितं हि मे केचित् कुर्वन्ति कर्माणि कामैरगतचेतसः त्यजन्तः प्रकृतिर्दैवीः यताहं लोकसङ्ग्रहं कच्चित् गुरुकुले वासं ब्रह्मन् स्मरसि नौ यतः द्विजो विज्ञाय विज्ञेयं तमसः पारमश्नुते स वै सत्कर्मणां साक्षात् द्विजातेर्यिह सम्भवः आद्योऽङ्गयत्राश्रमिणां यताहं ज्ञानदो गुरुः नन्वर्तको विदा ब्रह्मन् वर्णाश्रमवतां इह ये मया गुरुणा वाचा तरन्त्यञ्जो भवार्णवं नागमिज्या प्रजादिप्यां तपसोपशमेन वा तुष्येयं सर्वभूतात्मा गुरुशुश्रूषया यथा अपि न स्मर्यते ब्रह्मन् वृत्तं निवसतां गुरौ गुरुदारैश्चोदितानाम् इन्दनानायने क्वचित् प्रविष्टां महारण्यम् अपर्तौ सुमहद्विज वातवर्षमभूत् तीव्रं निष्ठुरास्तनयित्नवः सूर्यश्चास्तं गतस्तावत् तमसा चावृता दिशः निम्नं कूलं जलमयं न प्राज्ञायत किञ्चन वयं वृषं तत्र महानिलाम्बुभिः निगण्यमाना मुहुरम्बुसम्प्लवे दिशो विदन्तोत परस्परं वने गृहीतहस्ताः परिबभ्रिमातुराः एतद्विदित्वा उदिते रवौ सान्दीपनिर्गुरुः अन्वेषमानो न शिष्यान् आचार्यो पश्यदातुरान् अहो हे पुत्रकायूयम् अस्मदर्थेति दुःखिताः आत्मा वै प्राणिनां प्रेष्ठः तमनादृत्य मत्पराः एतदेव हि सच्चिष्यैः कर्तव्यं गुरुनिष्कृतं यद्वै विशुद्धभावेन सर्वार्थात्मार्पणं गुरौ तुष्टोऽगम्भोद्विजश्रेष्ठाः सत्याः सन्तु मनोरथाः छन्दांस्ययातयामानि भवन्त्विह परत्र च इत्थं विधान्यनेकानि वसतां गुरुवेश्मसु गुरोरनुग्रहेणैव पुमान् पूर्णः प्रशान्तये ब्राह्मण उवाच किमस्माभिरनिर्वृत्तं देवदेव जगद्गुरो भवता सत्यकामेन येषां वासा गुरावभूत् यस्य छन्दोमयं ब्रह्म देहावपनं विभो श्रेयसां तस्य गुरुषु वासोऽत्यन्तविडम्बनम् ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे श्रीधामचरिते अशीतितमो अध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः इति श्रीमद्भागवत महापुराणं दशमस्कन्धः
अथ 81तमोऽध्यायः। श्रीशुक उवाच सयुक्तं द्विजमुख्येन सह सङ्कतयन् हरिः सर्वभूतमनोऽभिज्ञः स्मयमानवुवाच तं ब्रह्मण्यो ब्राह्मणं कृष्णो भगवान् प्रहसन् प्रियं प्रेम्णा निरीक्षणेनैव प्रेक्षन् खलु सतां गतिः। श्रीभगवानुवाच किमुपायनमानीतं ब्रह्मन् मे भवता गृहात् अन्वप्युपाहृतं भक्तैः प्रेम्णा भूर्येव मे भवेत् भूर्यप्यभक्तोपहृतं न मे तोषाय कल्पते। पत्रं पुष्पं फलं तोयं यो मे भक्त्या प्रयच्छति तदहं भक्त्युपहृतम् अश्नामि प्रयतात्मनः। इत्युक्तोऽपि द्विजस्तस्मै व्रीडितः पतये श्रियः पृथुकप्रसृतिं राजन् न प्रायच्छदवाङ्मुखः सर्वभूतात्मदृक् साक्षात् तस्यागमनकारणं विज्ञाय चिन्तयन्नायं श्रीकामो मा भजत्पुरा पत्न्याः पतिव्रतायास्तु सखा प्रियचिकीर्षया प्राप्तो मामस्य दास्यामि सम्पदो मर्त्यदुर्लभाः। इत्थं विचिन्त्य वसनात् चीरबद्धान् द्विजन्मनः स्वयं जगार किमिदम् इति पृथुकतण्डुलान् नन्वेतद्वुपनीतं मे परमप्रीणनं सखे तर्पयन्त्यङ्गमां विश्वं ये ते पृथुकतण्डुलाः। इति मुष्टिं सकृज्जग्ध्वा द्वितीयां जग्धुमाददे तावत् श्रीर्जगृहे हस्तं तत्परा परमेष्टिनः। एतावतालं विश्वात्मन् सर्वसम्पत्समृद्धये अस्मिन् लोके तवामुष्मिन् पुंसस्त्वत्तोषकारणं ब्राह्मणस्तां तु रजनीम् उषित्वाच्युतमन्दिरे भुक्त्वा पीत्वा सुखं मेने आत्मानं स्वर्गतं यथा श्वोभूते विश्वभावेन स्वसुखेनाभिवन्दितः जगाम स्वालयं तात पत्न्यनुव्रज्य नन्दितः। स चालब्ध्वा धनं कृष्णान् न तु याचितवान् स्वयं स्वगृहान् व्रीडितो गच्छन् महद्दर्शननिर्वृतः अहो ब्रह्मण्यदेवस्य दृष्टा ब्रह्मण्यता मया यद्दरिद्रतमो लक्ष्मीम् आश्लिष्टो बिभ्रतो रसि क्वाहं दरिद्रः पापीयान् क्व कृष्णश्रीनिकेतनः ब्रह्मबन्धुरिति स्माहं बाहुभ्यां परिरम्भितः निवासितः प्रिया जुष्टे पर्यङ्के भ्रातरो यथा महिष्या वीजितश्रान्तो वालव्यजनहस्तया शुश्रूषया परमया पादसंवाहनादिभिः पूजितो देवदेवेन विप्रदेवेन देववत् स्वर्गापवर्गयोः पुंसां रसायां भुवि सम्पदां सर्वासामपि सिद्धीनां मूलं तच्चरणार्चनम् अदनोऽयं धनं प्राप्य माद्यन्वोच्चैर्न मां स्मरेत् इति कारुणिको नूनं धनं मे भूरि न ददात् इति तच्चिन्तयन्नन्तः प्राप्तो निजगृहान्तिकं सूर्यानलेन्दुसङ्काशैः विमानैः सर्वतो वृतं विचित्रोपवनोद्यानैः कूजद्विजकुलाकुलैः प्रोत्पुल्लकुमुदाम्बोज कह्लारोत्पलवारिभिः जुष्टं स्वलङ्कृतैः पुंभिः स्त्रीभिश्च हरिणाक्षिभिः किमिदं कस्य वास्तानं कथं ददिदमित्यभूत् एवं मीमांसमानं तं नरा नार्योमरप्रभागा प्रत्यगृह्णन् महाभागं गीतवाद्येन भूयसा पतिमागतमाकर्ण्य पत्न्युद्धर्षाति सम्भ्रमा निश्चक्राम गृहात्तूर्णं रूपिणी श्रीरिवालयात् पतिव्रता पतिं दृष्ट्वा
प्रेमोत्कण्ठाश्रुलोचना मीलिताक्ष्यनमद्बुद्ध्या मनसा परिशस्वजे पत्नीं वीक्ष्य विस्फुरन्तीं देवीं वैमानिकीम् इव दासीनां निष्ककण्ठीनां मध्ये भान्तिं स विस्मितः प्रीतस्वयं तया युक्तः प्रविष्टो निजमन्दिरं मणिस्तम्भशतोपेतं महेन्द्रभवनं यथा पयः पेननिभाशय्या दान्ता रुक्मपरीच्छदाः पर्यङ्का हेमदण्डानि चामरव्यजनानि च आसनानि च हैमानि मृदुपस्तरणानि च मुक्तादामविलम्बिनी वितानानि द्युमन्ति च स्वच्छस्फटिककुड्येषु महामारकतेषु च रत्नदीपाभ्राजमाना ललना रत्नसंयुधाः विलोक्य ब्राह्मणस्तत्र समृद्धि सर्वसम्पदां तर्कयामास निर्व्यग्रह स्वसमृद्धिं महेतुकीं नूनं बतैतन्मम दुर्भगस्य शश्वद्दरिद्रस्य समृद्धिहेतुः महाविभूतेरवलोकतोऽन्यो नैवोपपद्येत यदुत्तमस्य नन्वब्रुवाणो दिशते समक्षं याचिष्णवे भूर्यपि भूरिभोजः पर्जन्यवत्तत् स्वयं ईक्षमाणो दाशार्हकानां वृषभः सकामी किञ्चित् करोत्योर्वपि यत्स्वदत्तं सुहृत्कृतं फल्ग्वपि भूरिकारी मयोपनीतां पृथुकैकमुष्टिं प्रत्यग्रहीत् प्रीतियुतो महात्मा तस्यैव मे सौहृदसख्यमैत्री दास्यं पुनर्जन्मनि जन्मनि स्यात् महानुभावेन गुणालयेन विषज्जतस्तत्पुरुषप्रसङ्गः भक्ताय चित्रा भगवान् हि सम्पदो राज्यं विभूतिर्न समर्थयत् यजः अदीर्घबोधाय विचक्षण स्वयं पश्यन्निपातं धनिनां मदोद्भवम् इत्थं व्यवसितो बुद्ध्या भक्तोऽतीव जनार्दने विषयाञ्जाययात्यक्ष्यन् बुभुजेनातिलं पटः तस्य वै देवदेवस्य हरेर्यज्ञपतेः प्रभोः ब्राह्मणाः प्रभवो दैवं न तेभ्यो विद्यते परम् एवं स विप्रो भगवत्सुहृत्तदा दृष्ट्वा स्वभृत्यैरजितं पराजितं तद्ध्यानवेगोद्ग्रथितात्मबन्धनः तद्धामलेभे चिरतः सतां गतिम् एतद्ब्रह्मण्यदेवस्य श्रुत्वा ब्रह्मण्यतां नरः लब्धभावो भगवति कर्मबन्धात् विमुच्यते। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे पृथुकोपाख्यानं नाम 81तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द। ॐ श्रीकृष्णाय तुभ्यं नमः। इति श्रीमद्भागवत महापुराणं दशमस्कन्धः अथ 82तमोऽध्यायः। श्रीशुक उवाच अतैकदा द्वारवत्यां वसतो रामकृष्णयोः सूर्योपरागसुमहान् आसीत् कल्पक्षये यथा तं ज्ञात्वा मनुजा राजन् पुरस्ताद्येव सर्वतः समन्तपञ्चकं क्षेत्रं ययुश्रेयो विदित्सया निःक्षत्रियां महीं कुर्वन् रामशस्त्रभृताम्बरः नृपाणां रुधिरौघेन यत्र चक्रे महाव्रतान् ईजे च भगवान् रामो यत्र स्पृष्टोऽपि कर्मणा लोकस्य ग्राहयन्नीषु यतान्योगापनुत्तय महत्यां तीर्थयात्रायां तत्रागन् भारतीः प्रजाः
वृष्णयश्च तथा क्रूर वसुदेवाहुकादयः ययोर्भारत तत्क्षेत्रं स्वगमं क्षपयेष्णवः गदप्रद्युम्न साम्बाध्याः सुचन्द्रशुकसारणैः आस्ते अनिरुद्धो रक्षायां कृतवर्मा च योतपः ते रतैर्देवदिष्ण्याभैः हयैश्च तरलप्लवैः गजैर्नदद्भिरभ्राभैः नृभिर्विद्याधरद्युभिः व्यरोचन्तमहातेजाः पतिकाञ्चनमालिनः दिव्यसृग्वस्त्रसन्नाहाः कलत्रैः केचरा इव तत्र स्नात्वा महाभागा उपोष्य सुसमाहिताः ब्राह्मणेभ्यो ददोर्धेनुः वासस्रगृक्ममालिनीः रामह्रदेषु विधिवत् पुनराप्लुत्य वृष्णयः ददुस्वन्नं द्विजाग्र्येभ्यः कृष्णेनो भक्तिरस्विति स्वयं च तदनुज्ञाता वृष्णयः कृष्णदेवताः भुक्त्वोपविविशुः कामं स्निग्धच्छायाङ्घ्रिपाङ्घ्रिषु तत्रागतांस्ते ददृशुः सुहृत्सम्बन्धिनो नृपान् मत्स्योषी नरकौसल्य विदर्भ कुरु सृञ्जयान् काम्बोज कैकयान् मद्रान् कुन्तीनानर्तकेरलान् अन्यांश्चैवात्मपक्षीयान् परांश्च शतशो नृप नन्दादीन् सुहृदो गोपान् गोपीश्चोत्कण्ठिताश्चिरम् अन्योन्यसन्दर्शनहर्षरंहसा प्रोत्फुल्लहृद्वक्त्रसरोरुह श्रियः आश्लिष्य गाढं नयनैस्रवज्जला हृष्यद्वचोरुद्धगिरो ययुर्मुदम् स्त्रियश्च संवीक्ष्य मितोतिसौहृद स्मितामलापाङ्ग दृशोभिरेभिरे स्तनैस्तनान् कुङ्कुमपङ्करुषितान् निहत्य दोर्भिः प्रणयाश्रुलोचनाः ततोऽभिवाद्यते वृद्धान् यविष्टैरभिवादिताः स्वागतं कुशलं पृष्ट्वा चक्रुः कृष्णकथामितः प्रताभ्रातॄन् स्वश्रुर्वीक्ष्य तत्पुत्रान् पितरावपि भ्रातृपत्नीर्मुकुन्दं च जगौ संकतया शुचः कुन्त्युवाच आर्यभ्रातरहं मन्ये आत्मानम् अकृताशिषं यद्वापत्सुमद्वार्तां नानुस्मरत सत्तमाः सुहृदो ज्ञातयः पुत्रा भ्रातरः पितरावपि नानुस्मरन्ति स्वजनं यस्य दैवमदक्षिणं वसुदेव उवाच अम्बमास्मानसूयेता दैवक्रीडनकान्नरान् ईशस्य हि वशे लोकः कुरुते कार्यते तव कंसप्रतापिताः सर्वे वयं याता दिशं दिशं एतर्ह्येव पुनस्तानं दैवेनासादितस्वसः श्रीशुकौवाच वसुदेवोग्रसेनाध्यैः यदुभिस्तेर्चिता नृपाः आसन्नच्युतसन्दर्श परमानन्दनिर्वृताः भीष्मो द्रोणाम्बिकापुत्रो गान्धारी ससुता तथा सदाराः पाण्डवाः कुन्ती सृञ्जयो विदुरः कृपः कुन्तिभोजो विराटश्च भीष्मको नग्नजिन्महान् पुरुजिद्रुपदः शल्यो दृष्टकेतु सकाशिराट् दमघोषो विशालाक्षो मैथिलो मद्रकेकयो युधामन्यु सुशर्मा च ससुता बालिकादयः राजानो ये च राजेन्द्र युधिष्ठिरमनोव्रताः श्रीनिकेतं वपुः शौर्यैः सस्त्रीकं वीक्ष्य विस्मिताः अत ते रामकृष्णाभ्यां
सम्यक् प्राप्तसमर्हणाः प्रशशंसुर्मुदा युक्ता वृष्णीन् कृष्णपरिग्रहान् अहो भोजपते यूयं जन्मभाजो नृणाम् इह यत्पश्यता सकृत् कृष्णं दुर्दर्शम् अपि योगिनां यद्विश्रुतिश्रुतिनुदैदमलं पुनाति पादावने जनपयश्च वचश्च शास्त्रं भूः कालभर्जितभगापि यदङ्घ्रिपद्म स्पर्शोत्तशक्तिरभिवर्षति नो किलार्तान् तद्दर्शनस्पर्शनानुपतप्रजल्प शय्यासनाशनसयोनसपिण्डबन्धः येषां गृहे निरयवर्त्मनि वर्ततां वः स्वर्गापवर्गविरमस्वयमास विष्णुः श्रीशुक उवाच नन्दस्तत्र यदुन्प्राप्तान् ज्ञात्वा कृष्णपुरोगमान् तत्रागमद्वृतो गोपैः अनस्तार्तैर्दिदृक्षया तं दृष्ट्वा वृष्णयो हृष्टाः तन्वः प्राणमिवोत्थिताः परिशस्वजिरे गाढं चिरदर्शनकातराः वसुदेवः परेष्वज्य सम्प्रीतः प्रेम विह्वलः स्मरन् कंसकृतान् क्लेशान् पुत्रन्यासं च गोकुले कृष्णरामो परेष्वज्य पितरावभिवाद्य च न किञ्चनोचतुः प्रेम्णा साश्रुकण्ठो कुरुद्वः तावात्मासनमारोप्य बाहुभ्यां परिरभ्य च यशोदा च महाभागा सुतो विजहतुः शुचः रोहिणी देवकी चात परेष्वज्य व्रजेश्वरीं स्मरन्त्यो तत्कृतां मैत्रीं बाष्पकण्ठ्यो समोचतुः का विस्मरेत वां मैत्रीम् अनिवृत्तां व्रजेश्वरी अवाप्याप्यैन्द्रमैश्वर्यं यस्यानेह प्रतिक्रिया ये तावदृष्टपितरो युवयोस्म पित्रोः सम्प्रीणनाभ्युदयपोषणपालनानि प्राप्योषतुर्भवति पक्ष्मः यद्वदक्षणोः न्यस्ताव कुत्र च भयो न सतां परस्वः श्रीशुक उवाच गोप्यश्च कृष्णमुपलभ्य चिरादभीष्टं यत्प्रेक्षणे दृशिषु पक्ष्मकृतं शपन्ति दृग्भिर्हृदि कृतमलं परिरभ्य सर्वाः तद्भावमापुरपि नित्ययुजां दुरापं भगवान्स्तास्तथा भूता विविक्त उपसङ्गतः आश्लिष्यानामयं पृष्ट्वा प्रहसन्निदमब्रवीत् अपि स्मरत नः सख्यः स्वानामर्तचिकीर्षया गदांश्चिरायितान् चत्रु पक्षक्षपणचेतसः अप्यवज्ञायतास्मान् स्विदकृतज्ञा विशङ्कया नूनं भूतानि भगवान् युनक्ति वियुनक्ति च वायुर्यथा गणानीकं तृणं तूलं रजांसि च संयोज्या क्षिपति भूयः तथा भूतानि भूतकृते मयि भक्तिर्हि भूतानाम् अमृतत्वाय कल्पते दिश्या यदा सिंहत्स्नेहो भवतीनामधापणः अहं हि सर्वभूतानाम् आदिरन्तोऽन्तरं बहिः भौतिकानां यथा कंवाः भूर्वायुर्ज्योतिरङ्गणाः एवं एतानि भूतानि भूतेष्वात्मात्मना ततः उभयं मय्यतः परे पश्यताभातमक्षरे श्रीशुक उवाच अध्यात्मशिक्षया गोप्या एवं कृष्णेन शिक्षिताः तदनुस्मरणध्वस्त जीवकोशास्तमध्यगन् आहुश्च ते नलिननाभपदारविन्दं योगेश्वरैर्हृदि विचिन्त्यमागधबोधैः
संसारकूपपतितोत्तरणावलम्बं गेहञ्जुषामपि मनस्युदियात् सदा नः। ॐ इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे उत्तरार्धे वृष्णिगोपसङ्गमो नाम 82तमोऽध्यायः। सर्वत्र गोविन्दनाम संकीर्तनं गोविन्द गोविन्द।